श्रीनीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामात्रण्यसम्भूतं तं नमामि शनैश्चरम्। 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 श्रीनीलाञ्जनसमाभासं। रविपुत्रं यमाग्रजं छायामात्रण्डसम्भुतं तं नमामि शनैश्चरम्। श्रीनीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामात्रण्यसम्भुतं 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 तं नमामि शनैश्चरम्।